उमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशांकवह्निनयनं वंदे मुकुंदप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शंकरं अथ शिवमहिम्नस्तोत्रम् पुष्पदन्त उवाच तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधिय किमाधारोधाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुस्थो हत धिय कुतर्कोऽयं कांश्चिन् मुखरयति मोह
विधाय जगत अजन्मानो लोका किमवयववन्तो जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवन जननी कर्परिकरो यतो मन्दास्त्वां प्रत्यमरवरसं शेरत इमे पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपद्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनापथजुषां नृणामेको गम्यस्त्वमसि पयसा मरणगैव परशुरजिनं भस्म फणिन कपालं चेति तव वरद तन्त्रोपकरणं सुरास्तां तां वृद्धिं दधति च भवद्रूपिणः लिंगाष्टकम् निर्मलभासितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् बिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च ह्यछिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि ह्येकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो ह्येकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अर्पये सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् लक्ष्म्याः स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्येकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय
मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय Yeah.
Come on.